नरसिंहकवचं हृदयं योगि साध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभि ब्रह्म संस्तुतः। ऊरू मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभारा हर्ता योऽसौ नृकेसरी। सुरराज्यः प्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम्। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुः दक्षिणे तु महाज्वालस्तु नैऋतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः। नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितम्। भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्य संशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्ष दिव्यानां ग्रहाणां विनिवारणम्। वृश्चिकोरगसम्भूता विशापहरणं परम्। ब्रह्मराक्षसयक्षान्।